चतुष्त्रिंशदन्तना सहस्राणि चतुर्माहे तरत्समन्दिधावति द्रविणोदा द्रविणसस्तुरस्य द्रविणोदा सनारस्य प्रयंसद् द्रविणोदा वीरवती मिषन्नो द्रविणोदारासते दीर्घमायुः सूर्यो देवीं देवीं सूर्यः सूर्यो देवीमुषसा मुषसं देवीं सूर्यः सूर्यो देवीमुषसं देवीमुषसा मुषसं देवीं देवीमुषसं रोचमानान् रोचमानामुषसं देवीं देवीमुषसं रोचमानाम् उषसं रोचमानान् रोचमानामुषसा मुषसं रोचमानां पर्यो पर्यो रोचमानामुषसा मुषसं रोचमानां पर्याः रोचमानां मर्यो मर्यो रोचमानान् रोचमानां मर्यो तदमर्यो रोचमानान् रोचमानां पर्यो ना मर्यो न मर्यो मर्यो न योषां योषां न मर्यो मर्यो न योषां न योषां योषां न योषामभ्याभियोषां न योषामभि योषामभ्याभियोषां योषामभ्येत्येत्यभियोषां योषामभ्येति अभ्येत्येत्यभ्याभ्येति पश्चात् पश्चादेत्यभ्याभ्येति पश्चात् एति पश्चात् पश्चादेत्येति पश्चात् पश्चादिति पश्चात् यत्र नरो नरो यत्र यत्र नरो देवजन्तो नरो यत्र यत्र नरो देवजन्ताः नरो देवजन्तो देवजन्तो नरो नरो देवजन्तो युगानि युगानि देवजन्तो नरो नरो देवजन्तो युगानि देवजन्तो युगानि युगानि देवजन्तो देवजन्तो युगानि वितन्वते वितन्वते युगानि देवजन्तो देवजन्तो युगानि वितन्वते देवजन्त इति देवाजन्ताः युगानि वितन्वते वितन्वते युगानि युगानि वितन्वते प्रति प्रति वितन्वते युगानि युगानि वितन्वते प्रति वितन्वते प्रति प्रति वितन्वते वितन्वते प्रति भद्राजा भद्राज प्रति वितन्वते वितन्वते प्रति भद्राजा वितन्वत इति वितन्वते प्रति भद्राजा भद्राज प्रति प्रति भद्राजा भद्रं भद्रं भद्राज प्रति प्रति भद्राजा भद्रं भद्राजा भद्रं भद्रं भद्राजा भद्राजा भद्रं भद्रमिति भद्रं यज्ञो वै देवेभ्य उदक्रामत्तमिष्टिभिः प्रैढमैच्छन् यदिष्टिभिः प्रैढमैच्छं तदिष्टीनामिष्टित्वं तमन्वविन्दन्ननवित्तयज्ञो राध्नोति य एवं वेदाहूतयो वै नामैतायदाहुतय एताभिर्वै देवान् यजमानोक्पयति तदाहुतीनामाहुतित्वमूतयः खलु वेदानाम याभिर्देवा यजमानस्यापमायन्ति ये वै बन्धानो यास्तुतयस्तावाहूतयस्तु ये वै तत्स्वर्गयाणा यजमा।